गं गणपतये नमः। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जे कृष्णार्जुनधरं नागयज्ञोपवीतनं बालेन्दुसकलं मौलिं वन्देऽहं गणनायकम् चित्ररत्न विचित्रांग चित्रमाला विभूषितं कामरूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णाचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषिकोत्तममारुह्यं देवासुरमहाहवे योधिकाममहावीरं वन्देऽहं गणनायकम् गन्धर्वं सिद्धिविद्याधरै सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अंबिका हृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणनायाष्टकमिदं पुण्यं यः पठेत् तत्परः नरः सिद्ध्यन्ति सर्वकार्याणि विद्वान् धनवान् भवेत्। ओम नमः शिवाय। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षयमामृतात्। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षयमामृतात्। ओम श्रीं श्रिये नमः। ओम श्री महालक्ष्मी नमः। ओम श्री कमले कमलालये प्रसीद सकल सौभाग्यं देहि देहि।